षष्ठोऽध्यायः सूत उवाच एवं निशम्य भगवान् देवर्षेर्जन्मकर्म च भूयप्पृच्छ तं ब्रह्मन् व्यासः सत्यवती सुतः व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टभिस्तव वर्तमानो वयस्याते ततः किमकरोद् भवान् स्वायम्भुवकया वृत्त्या वर्तितं ते परं वयः कथं चेदत्मुदस्राक्षी काले प्राप्ते कले वरं प्राकल्पविषयामेतां मृतिं ते सुरसत्तम न ह्येष व्यवतात्काल एष सर्वनिराकृतिः नारद उवाच विष्णुभिर्विप्रवसिते विज्ञानादेष्टभिर्मम वर्तमानो वयस्याते तद एतदकारसम् एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजेनन्यगतौ चक्रे स्नेहानुबन्धनं शाश्वतन्त्राण कल्पासि योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषादारुमयी यत अगं च तद्ब्रह्मकुले उषिवां तस्तदेक्षया दिग्देशकालादुत्पन्नो बालकः पञ्चहायनः एकता निर्गतां गेगात् मुहन्तीं निशिगां पति सर्पो दशत्वता पृष्ट कृपणां कालचोदितः तदा तदगमीशस्य भक्तानां समवीप्सतः अनुग्रहं मन्यमानः प्रातिष्ठं दिशमुत्तमां वीताञ्चनपदां तत्र पुरग्रामव्रजाकरान् केटकर्वटवाटिश्च वनान्युपवनानि च चित्रधातुर्विचित्रादीन् इव भग्नभुजद्रुमान् जलाशयान् शिवजलान् नलिनी सुरसेविताः चित्रस्वनैः पत्ररथैः बिभ्रद्भ्रमरर्षियः नलवेणुसहस्तम्ब कुचकीचकगह्वरम् एके एवादियातोकम् अद्राक्षं विपिनं भगत् घोरं प्रतिभयाकारं व्यालोलोकशिवाचिरं परिश्रान्तोन्द्रियात्माकं दुष्परीतो बुभुक्षितः स्नात्वा पीत्वा कृते नद्या उपस्पृष्टे गदश्रमः तस्मिन्निभर्जेरण्ये पिप्पलोपस्था स्थितः आत्मनामात्मनामात्मस्तं यथाश्रुतचिन्तयं जायतः शरणाम्बोजं भावनिर्जितचेतसा औत्कण्ठ्या शुकलाशस्य हृद्यासीन्मे शनैर्हरिः प्रेमादिभरनिर्भिन्न पुलकाङ्गोतिनिर्वृतः आनन्दसंप्लवय लीनो नापश्यमुभयं मुने रूपं भगवतो यत्तत् मनःकान्तं सुशाभगम् अपश्यन् सहसोत्तस्ते वैक्लव्याद्दुर्मणा इव दिदृक्षस्तदहं भूयः प्रणीताय मनोकृति वीक्षमाणोऽपि नापश्यम् अवितृप्त इवादुरः एवं यदन्तं विजये मामाकागोचरो गिरां गम्भीरश्लक्ष्णया वाचा सुचप्रशमयन्निव अन्तस्मिन् जन्मनि इव भवान् मां द्रष्टुम् इगार्हति अविपक्वकषायानां दुर्दर्शोऽहं कुयोहिनां सकृद्यत्तस्थितं रूपम् एतत् कामाय देनग मत्कामशनकैः साधु सर्वान् मुञ्चति हृच्छयान् सत्सेवया दीर्घया ते जाता मयि दृढा मतिः हित्वा वद्यमिमं लोकं गन्तामज्जनतामसिः मतिर्मयि विबद्धेयं न विपद्येत कर्तिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तोपरराम तन्महद्भूतं नभोलिङ्गमलिङ्गमीश्वरम् अगं च तस्मै महतां मदीयसे शिष्णावनामं विदतेऽनुकम्पितः नामान्यनन्तस्य हतत्रपट्टन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यतं तस्तुष्टमनाकतस्पृशः कालं प्रतीक्षन् विमतो विमत्सरः एवं कृष्णमते ब्रह्मन् असक्तस्यात्मलात्मनः कालप्रादुरभूत्काले तदित्सौदामनीयता प्रयुज्यमाणे मयितां शुद्धां भागवतीं तनुम् आरब्धकर्मनिर्वाणो न्यपतत्पाञ्चबौद्धिकः कल्पान्तमिदमादाय शयनेऽम्ब सुतन्मदः शिशैरोरनुप्राणं विविशेऽन्तरहं विभो सहस्रयुगपर्यन्ते।
उत्तायेदं सुदृक्षतः मरीचिं मिश्रारुषयः प्राणेभ्योऽहं च जग्मिरे अन्तर्बहिश्चलोकांसीं पर्यम्यस्कन्दितव्रतः अनुग्रहन् महाविष्णो अविघातगति क्वचित् देवदत्तामिमां वीणां हरब्रह्मविभूषितां मोचयित्वा हरिकथां गायमानः सराम्यहं प्रगायतः सह वीर्याणि तीर्थपादप्रियश्रवाः आहूदैव मे शीघ्रं दर्शनं याति चेदसि एतद्यातु चित्तानां मात्रा स्पर्शेच्छया मुहुः भव सिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनं यमादिभिर्योगपतैः कामलो भवतो मुहुः मुकुन्दसेवया यद्दत् तदात्मतानुसाम्यति सर्वं तदिमाख्यातं यत्पृष्टोऽहं पयानः जन्मकर्म रहस्यं मे भवसत्स्वात्मदोषणं सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्रय वीणां प्रणयन् ययौ यादृच्छिको मुनिः अहो देवश्रीर्धन्योऽयं यत्कीर्तिं सार्गधन्वणः गायन्माद्यन्नितं तन्त्र्या प्रणयन्त्यातुरं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे षष्ठोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।